ॐ श्री हनुमते नमः। Shri Hanumat Sahasranama स्तोत्र का पाठ साधक के सभी कष्टों को दूर करता है और उसके सभी मनोरथ सिद्ध होते हैं। ॐ श्री हनुमते नमः। श्री हनुमत सहस्रनाम स्तोत्रम्। ध्यानम् अतुलित बलधामम् हेमशैलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। स्तोत्रम् श्रीरामचन्द्र उवाच। हनुमान् श्रीप्रदो वायु पुत्रो रुद्रो नघोजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणो कायो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो रसाधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्निरामयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः। भर्गो रामो रामभक्तः कल्याणप्रकृतिः स्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमः कपिः श्रेष्ठो ज्येष्ठो वैद्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखा ह्यजः अञ्जनासूनुरव्यग्रो ग्रामख्यातो धराधरः भूर्भुवः स्वर्महर्लोको जनलोकस्तपोव्ययः। सत्यम् ओङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवधर्मप्रतिष्ठाता रामेष्टः फाल्गुनप्रियः गोष्पदीकृतवारीशः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः मूर्णः सत्यः पीतवासा दिवाकर समप्रभः देवो दानविहारी च देवता भयभञ्जनः भक्तोदयो भक्तलब्धो भक्तपालन तत्परः। द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः। अक्षघ्नो रामदूतश्च शाकिनी जीवहारकः। बुभुकारः तारातिर्गर्वपर्वत मर्दनः। हेतुस्त्वहेतुः प्रांशुश्च विश्वभर्ता जगद्गुरुः। जगत्त्रेता जगन्नाथो जगदीशो जनेश्वरः। जगद्धितो हरिः श्रीशो गरुडस्मय भञ्जनः। पार्थध्वजो वायुपुत्रो मितपुच्छो मितविक्रमः। ब्रह्मपुच्छः परब्रह्म पुच्छो रामेष्टकारकः। सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः। कल्पस्थायी चिरञ्जीवी तपनश्च सदाशिवः। सन्नतिः सद्गतिर्भुक्ति मुक्तिदः कीर्तिदायकः। कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीपदः शिवः। भक्तोदयो भक्तगम्यो भक्तभाग्यप्रदायकः। उदधिक्रमणो देवः संसारभयनाशनः। वार्धिबन्धनकृतद्विश्व जेता विश्वप्रतिष्ठितः। लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः। भूतावासो वासुदेवो वासुस्त्रिभुवनेश्वरः। श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जकः। कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः। विश्वभोक्ताथमारघ्नो ब्रह्मचारी जितेन्द्रियः। ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलाहत राक्षसः। समीरतनुजो वीरो वीरतारो जयप्रदः। जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः। पुण्यकीर्तिः पुण्यगतिर्जगत्पावनपावनः। देवेशो जितमारोथ रामभक्तिविधायकः। ध्याता ध्येयो लयः साक्षी चेता चैतन्यविग्रह। ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः। विभीषणप्रियः शूरः पिप्पलाश्रय सिद्धिदः। सिद्धः सिद्धाश्रयः कालो महोक्षः कालजान्तकः। लङ्केश निधनस्थायी लङ्कादाहक ईश्वरः। चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः। कपिलः कपिशः पुण्य राशिर्द्वादश राशिगः। सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः। लक्ष्मणप्राणदाता च सीता जीवनहेतुकः। रामध्येयो हृषीकेशो विष्णुभक्तो जटीबली। देवारिदर्पहा होता धाता कर्ता जगत्प्रभुः। नगरग्रामपालश्च शुद्धो बुद्धो निरद्रपः। निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः। हनुमांश्च दुराराध्य स्तपः साध्यो महेश्वरः। जानकी धन शोकोत्थ तापहर्ता परात्परः। वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः। भाग्यदो निर्मलो नेता पुञ्छलङ्का विदाहकः। पुच्छबद्ध यातु धानो यातु धानत्रिपुप्रियः। छायापहारि भूतेशो लोकेशः सद्गतिप्रदः। प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः। सौम्यो गुरुः काव्यकर्ता भक्तानां च वरप्रदः। भक्तानुकम्पि विश्वेश्वः पुरुहूतः पुरन्दरः। क्रोधहर्ता तमोहर्ता भक्ताभयवरप्रदः। अग्निर्विभावसुर्भास्वान् यमो निर्ऋक्तिरेव च। वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः। रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः। राहुः केतुर्मरुद्धोता दाता हर्ता समीरजः। मशकीकृतदेवारिः दैत्यारिः मधुसूदनः। कामः कपिः कामपालः कपिलो विश्वजीवनः। भागीरथी पदाम्भोजः सेतुबन्धविशारदः। स्वाहा स्वधा हविः काव्यं हव्यवाह प्रकाशकः। स्वप्रकाशो महावीरो लघुरूर्जितविक्रमः। उड्डीनोड्डीन गतिमान सद्गतिः पुरुषोत्तमः। जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः। विपाप्मा निष्कलङ्कोऽथ महान् महदहङ्कृतः। खं वायुः पृथिवी चापो वह्निर्दिक्पाल एव च। क्षेत्रज्ञः क्षेत्रहर्ता च पल्वलीकृतसागरः। हिरण्मयः पुराणश्च खेचरो भूचरोमरः। हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः। वेदान्त वेद्य उद्गीथो वेद वेदाङ्गपारगः। प्रतिग्रामस्थितिः सत्यः स्फूर्तिदाता गुणाकरः। नक्षत्रमालिभूतात्मा सुरभिः कल्पपादपः। चिन्तामणिर्गुणनिधिः प्रजाधारो ह्यनुत्तमः। पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् शर्वरीपतिः। किलकिलारावसंस्त्रस्त भूतप्रेतपिशाचकः। ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान्। अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः। नादरूपः परं ब्रह्म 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 पुरातनः। एको नेको जनः शुक्लः स्वयं ज्योतिर्नाकुलः। ज्योतिर्ज्योतिर्नादिश्च सात्विको रजसस्तमः। तमोहर्ता निरालम्बो निराकारो गुणाकरः। गुणाश्रयो गुणमयो बृहत्कर्मा बृहद्यशा। बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्वसनः। बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः। बृहज्जानुर्बृहत्कार्यो बृहत्पुच्छो बृहत्करः। बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः। बृहच्छक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः। बृहल्लोकन्नुतो द्रष्टा विद्यादाता जगद्गुरुः। देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः। सप्तपातालगामी च मलयाचल संश्रयः। उत्तराशास्थितः श्रीदो दिव्यौषधीवशः खगः। शाखामृगः कपीन्द्रोऽथ पुराणश्रुतिचञ्चुरः। चतुरब्राह्मणो योगी योगगम्यः परावरः। अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः। अपराजितो जितारातिः सदानन्दो दयायुतः। गोपालो गोपतिर्गोप्ता कलिकालपराशरः। मनोवेगी सदा योगी संसारभयनाशनः। तत्त्वदाताथ तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः। शुद्धो बुद्धो नित्यमुक्तो भक्तराजो जयद्रथः। प्रलयो मितमायश्च मायातीतो विमत्सरः। मायाभर्जितरक्षाश्च मायानिर्मितविष्टपः। मायाश्रयश्च निर्लेपो मायानिवर्तकः सुखम्। सुखी सुखप्रदो नागो महेशकृतसंस्तवः। महेश्वरः सत्यसन्धः शरभः कलिपावनः। सहस्रकन्धरबल विध्वंसन विचक्षणः। सहस्रबाहुः सहजो द्विबाहुर्द्विभुजोऽमरः। चतुर्भुजो दशभुजो हयग्रीवः खगाननः। कपिवक्त्रः कपिपतिर्नरसिंहो महाद्युतिः। भीषणो भावगो वन्द्यो वराहो वायुरुद्धृक। लक्ष्मणप्राणदाता च पराजित दशाननः। पारिजात निवासी च वटुरवचनकोविदः। सुरसास्य विनिर्मुक्तः सिंहिका प्राणहारकः। लङ्कालङ्कारविध्वंसी वृषदंशकरूधृक। रात्रि संचार कुशलो रात्रिञ्चर गृहाग्निदः। किङ्करान्तकरो जम्बो मालिहन्तोग्ररूपधृक। आकाशचारी हरिगो मेघनादः रणोत्सुकः। मेघगम्भीर निनदो महारावण कुलान्तकः। कालनेमि प्राणहारी मकरीशापमोक्षदः। रसो रसज्ञः सम्मानो रूपं चक्षुः श्रुतिर्वचः। घ्राणो गन्धः स्पर्शनं च स्पर्शोऽहङ्कारमानगः। नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः। गिरीशो गिरिजाकान्तो दुर्वासाः कविरङ्गिराः। भृगुः वसिष्ठः च्यवनो नारदस्तम्बरो मलः। विश्वक्षेत्रो विश्वबीजो विश्वनेत्रश्च विश्वपः। याजको यजमानश्च पावकः पितरस्तथा। श्रद्धा बुद्धिः क्षमा तन्द्रा मन्त्रो मन्त्रयिता स्वरः। राजेन्द्रो भूपतिरुण्ड माली संसार सारथिः। नित्यसम्पूर्णकामश्च भक्तकामधुगुत्तमः। गणपः केशवो भ्राता पिता माता च मारुतिः। सहस्रमूर्धानेकास्यः सहस्राक्षः सहस्रपात्। कामजित् कामदहनः कामः कामफलप्रदः। मुद्रापहारी रक्षोघ्नः क्षितिभार हरो बलः। नखदंष्ट्रायुधो विष्णुः भक्ता भयवरप्रदः। दर्पहा दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान्। महानिधिर्महाभागो महाभर्गो महर्धिदः। महाकारो महायोगी महातेजा महाद्युतिः। महासनो महानादो महामन्त्रो महामतिः। महागमो महोदारो महादेवात्मको विभुः। रौद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः। अम्भोधिलङ्घनः सिंहः सत्यधर्मप्रमोदनः। जितामित्रो जयः सोमो विजयो वायुनन्दनः। जीवदाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः। सिद्धार्थः सिद्धिदः सिद्धः सङ्कल्पः सिद्धिहेतुकः। सप्तपातालचरणः सप्तर्षिगणवन्दितः। सप्ताब्धिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः। सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः। सप्तस्वर्लोकमुकुटः सप्तहोता स्वराश्रयः। सप्तच्छन्दो निधिः सप्तछन्दः सप्तजनाश्रयः। सप्तसामोपगीतश्च सप्तपातालसंश्रयः। मेधादः कीर्तिदः शोक धारी दौर्भाग्यनाशनः। सर्वरक्षाकरो गर्भ दोषः पुत्रपौत्रदः। प्रतिवादी मुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखः बन्धमोक्षदः। नवद्वारपुराधारो नवद्वारनिकेतनः। नरनारायणस्तुत्यो नवनाथ महेश्वरः। मेखली कवची खड्गी भ्राजिष्णुश्जिष्णुसारथिः। बहुयोजन विस्तीर्ण पुच्छः पुच्छहतासुरः। दुष्टग्रह निहन्ता च पिशाचग्रहघातकः। बालग्रह विनाशी च धर्मनेता कृपाकरः। उग्रकृत्यः उग्रवेग उग्रनेत्रः शतक्रतुः। शतमन्युनुतः स्तुत्यः स्तुतिः स्तोता महाबलः। समग्रगुणशाली च व्यग्रो रक्षो विनाशकः। रक्षोऽग्निदाहो ब्रह्मेशः श्रीधरो भक्तवत्सलः। मेघनादो मेघरूपो मेघवृष्टिनिवारकः। मेघजीवन हेतुश्च मेघश्यामः परात्मकः। समीरतनयो योद्धा नृत्यविद्याविशारदः। अमोघो मोघदृष्टिश्च इष्टदोरिष्टनाशनः। अर्थोऽनर्थापहारी च समर्थो रामसेवकः। अर्थिवन्द्यो सुरारातिः पुण्डरीकाक्ष आत्मभूः। सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः। अचलोद्धारको नित्यः सेतुकृद् रामसारथिः। आनन्दः परमानन्दो मत्स्यः कूर्मो निराश्रयः। वाराहो नरसिंहश्च वामनो जमदग्निजः। रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः। नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः। कर्माध्यक्षः सुराध्यक्षो विश्रामो जगतीपतिः। जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः। सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः। नखदारीतरक्षाश्च नखयुद्ध विशारदः। कुशलः सुधनः शेषो वासुकिस्तक्षकस्तथा। स्वर्णवर्णो बलाढ्यश्च पुरुजेता घनाशनः। कैवल्यरूपः कैवल्यो गरुडः पन्नगोरगः। किलकिलरावः तारातिर्गर्वपर्वतभेदनः। वज्राङ्गो वज्रदंष्टश्च भक्तवज्रनिवारकः। नखायुधो मणिग्रीवो ज्वालामाली च भास्करः। प्रौढप्रतापस्तपनो भक्ततापनिवारकः। शरणं जीवनं भोक्ता नानाचेष्टो ह्यचञ्चलः। स्वस्तिमान स्वस्तिदो दुःख शातनः पवनात्मजः। पावनः पवनः कान्तो भक्तागः सहनो बली। मेघनाद रिपुः मेघ नाद संहत राक्षसः। क्षरोक्षरो विनीतात्मा वानरेशः सतां गतिः। श्रीकण्ठः शितिकण्ठश्च सहायः सहनायकः। अस्थूलस्त्वनणुर्भर्गो दिव्यः संसृतिनाशनः। अध्यात्मविद्यासारश्च ह्यध्यात्मकुशलः सुधिः। अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः। सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः। अञ्जना प्राणलिङ्गश्च वायुवंशोद्भवः शुभः। भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृक्। मैनाकवन्दितः सूक्ष्म दर्शनो विजयो जयः। क्रान्तदिङ्मण्डलो रुद्रः प्रकटी कृतविक्रमः। कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः। लम्बौष्ठः कुण्डली चित्र माली योगविदाम्बरः। विपश्चित् कविरानन्द विग्रहो नल्पशासनः। फाल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः। योगविद् योगकर्ता च योगयोनिर्दिगम्बरः। अकारादिहकारान्त वर्णनिर्मितविग्रह। उलूखल मुखः सिद्ध संस्तुतः प्रथमेश्वरः। श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः। सुशर्मामित शर्मा च नारायण परायणः। जिष्णुर्भविष्णुरोचिष्णु ग्रशिष्णुः स्थाणुरेव च। हरिरुद्रानुसेकोऽथ कम्पनो भूमिकम्पनः। गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः। नागकन्याभयध्वंसी रुक्मवर्णः कपालभृत। अनाकुलो भवोपायो अनपायो वेदपारगः। अक्षरः पुरुषो लोक नाथ ऋक्षप्रभुदृढः। अष्टाङ्गयोगफलभुक सत्यसन्धः पुरुष्टुतः। अश्मशानस्थाननिलयः प्रेतविद्रावणक्षमः। पञ्चाक्षर परः पञ्च मातृको रञ्जनध्वजः। योगिनी वृन्दवन्दश्रीः शत्रुघ्नोऽनन्तविक्रमः। ब्रह्मचारीन्द्रियरिपुः धृतदण्डो दशात्मकः। अप्रपञ्चः सदाचारः शूरसेना विदारकः। वृद्धः प्रमोद आनन्दः सप्तदीपपतिन्धरः। नवद्वारपुराधारः प्रत्यग्रह सामगायकः। षट्चक्रधाम स्वर्लोका भयकृन्मानदो मदः। सर्ववश्यकरः शक्ति रनन्तोऽनन्तमङ्गलः। अष्टमूर्तिर्नयोपेतो विरूपः सुरसुन्दरः। धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः। नन्दिप्रियः स्वतन्त्रश्च मेखली डमरुप्रियः। लौहाङ्गः सर्वविद्धन्वी खण्डलः शर्व ईश्वरः। फलभुक् फलहस्तश्च सर्वकर्मफलप्रदः। धर्माध्यक्षो धर्मपालो धर्मो धर्मप्रदोऽर्थदः। पञ्चविंशतितत्त्वज्ञ तारको ब्रह्मतत्परः। त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः। ऊर्जस्वान् निष्कलः शूली मौलिर्गर्जनिशाचरः। रक्ताम्बरधरो रक्तो रक्तमाल्यो विभूषणः। वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा। जयो जय परिवारः सहस्रवदनः कपिः। शाकिनी डाकिनी यक्ष रक्षो भूतप्रभञ्जकः। सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः। शम्भुतेजाः सार्वभौमो विष्णुभक्तः प्लवङ्गमः। चतुर्नवतिमन्त्रज्ञ पौलस्त्य बलदर्पः। सर्वलक्ष्मीप्रदः श्रीमान् अङ्गदप्रिय ईडितः। स्मृतिबीजं सुरेशानः संसारभयनाशनः। उत्तमः श्रीपरिवारः श्रितो रुद्रश्च कामधुक्। इति मन्त्रमहार्णवे पूर्वखण्डे नवमतरङ्गे श्रीरामकृतं श्रीहनुमत्सहस्रनामस्तोत्रं सम्पूर्णम्।